श्री संकष्ट नाशन गणेश स्तोत्रम्। ओम प्रणम्य शिरसा देवं गौरी पुत्रं विनायकं भक्तावासां स्मरे नित्यमायुष्कामार्थ सिद्धये भक्तावासां स्मरे नित्यमायुष्कामार्थ सिद्धये प्रथमं वक्रतुंडं च एकदंतं द्वितीयकं तृतीयं कृष्णपिंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचंद्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नमानि त्रिसंध्यं यः पठेन नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् वित्तार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् संवत्सरेण सिद्धिं च लभते नात संशय अष्टभयो ब्रह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री नारद पुराणे संकष्टनाशनम् नाम गणेश स्तोत्रम् सम्पूर्णम्।